दामोदराय नमः संग्रहणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परमात्मने नमो नमः पृथिव्याः पृथ्वी मंत्रस्य सार्वजनिक नक्षत्रों తీసుకోండి वासुं చేసి మేడం పక్కన చటవరికి ओम पृथिव्याः पृथ्वी मंत्रस्य मेरो पृष्ठर्षेः कूर्मो देवता सुतलं छन्दः आसने विनियोगः अन्तासनाय नमः प्रणवस्य परब्रह्मर्षिः परमा आत्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः प्राणायामं చేయండి ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापोज्योतिरसोमृतं ब्रह्म भूर्भुवस्सुराप ओम मम अनुकोण्डि यजमानस्य उपाध्यक्षे द्वारा श्री परमेश्वर बुद्धिस्य परमेश्वर प्रीत्यर्थं शुभे शोभने मंगले मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय प्रार्थे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यदेः पुत्राश्च सर्वान् कामाश्च देहि मे दीपराजाय विद्महे स्वप्रकाशाय धीमहि तन्नो ज्योतिप्रचोदयात्। अम्मा कुछ कुकुमा विनायक వీడియోస్ ఒక పువ్వు 2 లక్షల చేతిలో పట్టుకోండి సార్ అందరూ నమస్కారం చేయండి అందరూ చెప్పండి మాతృదేవో భవ పితృదేవో భవ ఆచార్య దేవో భవ అతిథి దేవో భవ ఇష్టదేవతాభ్యో నమః కులదేవతాభ్యో నమః గ్రామదేవతాభ్యో నమః प्रार्थना पूर्वक नमस्कारं समर्पयामि। ओम मंगल मुहूर्तैर् महायं मुहूर्त सुमुहूर्तो सुरगृह्णन्तो अस्मिन् मुहूर्त काले सूर्यादीनां नवानां ग्रहाणाम् अत्यंत अनुकूल्यता फलसिद्धिरस्तु।